मम रामायण पुस्तकम् आवश्यकम्, कृपया ददाति वा? एतत् मम स्वकीयं पुस्तकम्। अद्य एकवारमेव ददामि। एकवारं ददामि, पुनः न ददामि। स्वीकरोतु। धन्यवादः। स्वागतम्। एकवारम्। अहं द्विवारं शब्दं कृतवान्। अहं द्विवारं दन्तधावनं करोमि। अहं द्विवारं दन्तधावनं करोमि। अहं दिने त्रिवारम् आहारं स्वीकरोमि। वारम्। अहं वदामि, भवन्तः वदन्तु। एकवारम्, द्विवारम्, त्रिवारम्, चतुर्वारम्, पञ्चवारम्, षड्वारम्, सप्तवारम्, अष्टवारम्, नववारम्, दशवारम्। अहम् एकं वदामि, भवन्तः वारं योजयित्वा वदन्ति वा? एकम्, द्वे, द्विवारम्, त्रीणि, त्रिवारम्, चत्वारि, किम्? पञ्च, षड्, सप्त, अष्ट, नव, दश, वारम्। इदानीम् एकं नूतनम् अभ्यासं कुर्मः। अहं कः किं कृतवान् इति वाक्यं वदामि। वाक्यस्य अनन्तरं संख्यामपि वदामि। भवन्तः वारम् इति योजयित्वा वाक्यं सम्यक् कुर्वन्तु। कुर्वन्ति वा? उदाहरणार्थं, बालकः शालां गच्छति। एकम्। बालकः एकवारं शालां गच्छति। वदतु। बालकः एकवारं शालां गच्छति। सः भोजनं करोति। एकम्। सः एकवारं भोजनं करोति। अहं चायं पिबामि। द्वे। अहं द्विवारं चायं पिबामि। माता पाकं करोति। त्रीणि। माता त्रिवारं पाकं करोति। गणेशः काशीं गतवान्। द्वे। गणेशः द्विवारं काशीं गतवान्। अध्यापकः पाठितवान्। दश। अध्यापकः दशवारं पाठितवान्। श्रीकृष्णः शिशुपालस्य अपराधं सोढवान्। शतम्। श्रीकृष्णः शतवारं शिशुपालस्य अपराधं सोढवान्। सप्ताहे तैलस्नानम् उत्तमम्। एकम्। सप्ताहे एकवारं तैलस्नानम् उत्तमम्। अहम् एकां विनोदकणिकां वदामि। एकः विद्यालयः। विद्यालये एकः छात्रः उक्तवान्, अस्माकम् अध्यापकस्य वर्षे द्विवारमेव कोपः आगच्छति इति। अन्यः छात्रः उक्तवान्, एवं वा? आम्। प्रथमः उक्तवान्, एकवारं कोपः आगच्छति चेत् षण्मासपर्यन्तं तिष्ठति इति उक्तवान्। अस्तु, इदानीम् अहम् उत्तरं वदामि। उत्तरस्य प्रश्नं पृच्छन्ति वा? त्रयोदशवारं सूर्यनमस्कारं करोति। अहं सप्ताहे त्रिवारं मन्दिरं गच्छामि। भवान् सप्ताहे कतिवारं मन्दिरं गच्छति? सज्जनाः
ఏకవారమేవ వదంతి. సంభాషణ సందేశः మాసే ఏకవారం ప్రకాశితः భవతి. మాతా దశవారం పఠతు ఇతి వదతి. దినే ద్వివారం వార్తాం శృణోమి. బాబర్ బహువారం భారతస్య ఉపరి ఆక్రమణం కృతవాన్. అహం ద్వివారం స్నానం కరోమి.